कारकाः। ओं लमित वायुस्तव वायुदेवता पापसुरशोषणे पापसुरदहने प्राणप्रतिष्ठमन्त्रः ब्रह्मा विष्णु महेश्वर शङ्कराख्याश्रीदेवता हरं सुराशक्तै हरिबन्धुनामदास सुदशजस्ता प्राणप्रतिष्ठेऽर्थं विनियोगं प्राणप्रतिष्ठं तु जस्ति प्राणः किरन्तु ते जस्ति प्राणः। ॐ तिष्ठन्तु ते। ॐ चन्दनस्य महापुण्यं सर्वनाशनम् आपदहृदि नित्यं लक्ष्मस्ति सर्वदा सवारिष्टनं सवारिष्टनं सिन्दुरीप्रतिनिष्ठौ। आखतानि गतानि ददामि धराय हेतुभ्यं ददाम्यहं नागस्य हुतः हरिबन्धुनामदासने नागस्य हरिबन्धुनामदासः तस्य पुत्रायु धनसौच प्राप्ति कामं तस्य त्रिनाथबलाक्रमाणि उच्यते विनियोगाः। दीप जलाओ धूप जलाओ। ओम दीपं ज्योति परम ब्रह्मं दीपं ज्योति जनार्दनं दीपं ज्योति हृदि पापं संध्या दीपं नमस्ते दीपं यावतं सतः शुच्यं समप्रभो अतुलिततपदस्यामि व्रतपते सुदीपकं सुप्रकाशमहादीपे सर्वस्तत्विरापः वनिनं ज्योतितं दीपं पञ्चदेवाः नमस्ते दीपं नमः धूपं नमः अवलुकवलुश्चैवं शनैश्चरीकृतं धूपं ददामि देवे पञ्चदेव।